मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रं च मे भयञ्च मे सुगञ्च मे शयनञ्च मे श्रूषा च मे सुदिनञ्च मे हरिः नमस्कारः। अद्य वेदांत परिभाषा कार्यागारस्य चतुर्थं दिनं व्याख्यातारः न्याय वेदांत मीमांसादि शास्त्रेषु विद्वांसः मैलापुर संस्कृत महाविद्यालये प्राध्यापकाः डॉक्टर महेश्वरन के एस महोदयाः उपस्थिताः। तान् द्वितीय दिने अस्मिन् विश्वविद्यालयस्य पक्षतः स्वागतं व्याहरामि। पुनश्च सर्वेभ्यः उपस्थितेभ्यः जिज्ञासुभ्यः स्वागतं वितीर्य अद्यतन पाठस्य प्रारम्भाय अनुरुन्धे आचार्यान्। यद विद्या विलासेन भूत भौतिक सृष्टयः तन्नौमि परमात्मानं सच्चिदानंद विग्रहम्। उपस्थितान् सर्वान् प्रणम्य जिज्ञासून् अभिनन्द्य पुनः अद्य ह्यः यत्र समापितं ततः आरभ्य व्याख्यानं कर्तुं आरभे। मनसः इन्द्रियत्वं नाङ्गीक्रियते इत्यस्मिन् विषये निरूपणं कृत्वा परिसमापितमासीत्। तदुपरि अन्यदपि मया उक्तं, वस्तुतस्तु सिद्धान्तरीत्या अङ्गीक्रियते इत्युक्तम्। परिभाषाकारैरपि अस्यैव ग्रन्थस्य अन्ते स्वसिद्धान्तरीत्या मनसः इन्द्रियत्वम् अङ्गीकृत्यापि काश्चन पङ्क्तयः रचिताः वर्तन्ते इत्युक्तम्। एवञ्चेत् सिद्धान्तरीत्या यदि अङ्गीक्रियते तर्हि यदर्थम् अयं विषयः निरूपयितुम् आरब्धः? एकं प्रश्नं कृत्वा तस्य समाधानत्वेन खलु इदम् आरब्धम्। सः प्रश्नः पुनः तिष्ठत्येव इति शङ्का भविष्यति। कथमिति चेत्, अयं विषयः किमर्थं निरूपितः इति एकवारं स्मरन्तु। कामसंकल्पः इच्छा द्वेषः इत्येवं ये ये विकाराः नैयायिकैः आत्मनः गुणाः इत्युच्यन्ते ते सर्वे अस्माकं मते मनसः विकाराः इत्युक्तम्। तदानीं प्रश्नः कृतः, यदि मनसः इमे विकाराः तर्हि एते विकाराः अस्माकं प्रत्यक्षाः न स्युः, यतोहि मनः अतीन्द्रियपदार्थः खलु वर्तते। नैयायिकानां तु अयं क्लेशो नास्ति, यतः तेषां मते एते सर्वेपि आत्मनि वर्तन्ते, आत्मा तु मनोजन्यप्रत्यक्षस्य विषयः। तेषां मते मनः इन्द्रियं भवति, मनोजन्यं यत् प्रत्यक्षम् अहम् इति प्रत्यक्षं, तस्य प्रत्यक्षस्य आत्मा विषयो भवति। एवञ्च आत्मनः प्रत्यक्षत्वयोग्यत्वमस्ति इति कृत्वा आत्मधर्माणाम् एतेषां प्रत्यक्षत्वं तैर्निरूपयितुं शक्यते, युष्माभिस्तु निरूपयितुं न शक्यते इति प्रश्नकृतः। तस्य समाधानत्वेन उक्तं, मनः इन्द्रियमेव न इति। परन्तु इदानीम् उच्यते स्वकीयमतरीत्या इन्द्रियमिति स्वीक्रियते च इति, नैयायिकैः उक्तम् इन्द्रियत्वं निराक्रियते इत्येव, स्वकीयरीत्या इन्द्रियत्वं स्वीक्रियते च इत्युक्तम्। यदि स्वीक्रियते तर्हि सः प्रश्नः तदवस्थो वर्तते किल इति शङ्का भवति। तदा किं समाधानं वक्तव्यम् इति चेत्, क्लेशो मास्तु, इन्द्रियमिति स्वीकुर्मः, तथापि इन्द्रियवेद्यत्वं मनसो नास्ति इत्येव नैयायिकैः उक्तम्। यदि इन्द्रियं तदिन्द्रियवेद्यं न भवति इत्येव किल नैयायिकैः उक्तम्।
तद्मयापि स्वीक्रियते मनः इन्द्रियं न न मनः इन्द्रियं भवतु परन्तु इन्द्रियवेद्यं न तर्हि प्रत्यक्षत्वं न स्यात् मनोधर्माणाम् इति चेन्न मम मते इन्द्रियजन्यम् इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति प्रत्यक्षस्य लक्षणं न स्वीकृतमस्ति किन्तु केचन पदार्थाः साक्षिवेद्याः स्वीक्रियन्ते साक्षिवेद्यम् इति तस्य व्यवहारः साक्षी इत्युक्ते आत्मैव आत्मना एव प्रकाश्यते स्वप्रकाशेन आत्मना इन्द्रियाद्यपेक्षां विनैव केचन पदार्थाः प्रकाश्यन्ते इति स्वीकृतमस्ति एवञ्च नैयायिकैः आत्मधर्माः इति ये उच्यन्ते ते सर्वेपि अस्माकं मते मनोधर्माः ते च इन्द्रियवेद्याः भवन्ति भवन्ति वा न भवन्ति इन्द्रियवेद्यत्वं न वक्तव्यं किन्तु साक्षिवेद्यत्वमेव वक्तव्यं तथा च मनसः इन्द्रियवेद्यत्वं नास्ति चेत् मास्तु साक्षिवेद्यत्वं वक्तुं शक्यते तावता अस्माकं सिद्धान्तः निरूपयितुं शक्यते अनुभवविरोधश्च नास्ति इति समाधातुं शक्नुमः अथवा इदमपि वक्तुं शक्यते मनसः इन्द्रियत्वेन रूपेण अप्रत्यक्षत्वेपि मनस्त्वेन रूपेण प्रत्यक्षत्वमस्ति इत्यपि समाधानं कर्तुं शक्यते मनसः इन्द्रियत्वेन रूपेण अप्रत्यक्षत्वेपि मनस्त्वेन रूपेण प्रत्यक्षत्वं वक्तव्यम् इति अर्थः एक एव पदार्थः प्रत्यक्षः इत्युच्यते अप्रत्यक्षः इत्युच्यते एकेन रूपेण प्रत्यक्षः अपरेण रूपेण अप्रत्यक्षः इत्येतत् सर्वं किं शास्त्रभाषया किमपि उक्त्वा कथञ्चित् अग्रे गम्यते इति न इति न मन्तव्यम् एतादृशव्यवहारास्तु लोके बहुत्र अस्माकम् अपेक्ष्यन्ते लोकापेक्षया एव एते व्यवहाराः शास्त्रेणापि क्रियन्ते यतोहि पश्यन्तु इन्द्रियाणाम् अप्रत्यक्षत्वम् इति तु अद्वैतमतेपि अस्ति एव इन्द्रियाणाम् अप्रत्यक्षत्वं नाम इन्द्रियवेद्यत्वं नास्ति इत्येव न साक्षिवेद्यत्वमपि नास्ति वस्तुगत्या किमपि इन्द्रियम् इन्द्रियवेद्यम् अपि न साक्षिवेद्यमपि न इत्येव वस्तुगत्या वक्तव्यम् अद्वैतमते स्थित्वापि कर्मेन्द्रियाणि सन्ति मया उक्तं बहिर्यद्दृश्यते तन्न कर्मेन्द्रियं ज्ञानेन्द्रियमपि बहिर्यद्दृश्यते तन्न ज्ञानेन्द्रियं बहिस्तु चक्षुषः गोलकं दृश्यते श्रोत्रेन्द्रियस्य गोलकं कर्णशुष्कुली दृश्यते इन्द्रियं तु बहिर्न दृश्यते चक्षुषा न दृश्यते इत्येव न केनापि इन्द्रियेण न दृश्यते केवलेन साक्षिणापि न प्रकाश्यते इत्येव वक्तव्यं तर्हि इन्द्रियाणां सर्वेषाम् अप्रत्यक्षत्वम् इति अद्वैतिनामपि सम्मतमस्ति तथा च प्रश्नः तिष्ठति मनः इन्द्रियम् इति स्वीक्रियते तर्हि मनसः प्रत्यक्षत्वं न भवति तर्हि मनोधर्माणामपि साक्षिवेद्यत्वं वक्तुं न शक्यते इति चेत् तस्य समाधानं मया इदानीं द्वितीयं समाधानम् उक्तं मनसः इन्द्रियत्वेन रूपेण अप्रत्यक्षत्वेपि मनस्त्वेन रूपेण प्रत्यक्षत्वं वक्तुं शक्यते इति एतत् कथम् ईदृशं समाधानम् इति चेत् लोके पश्यन्तु मम पिता पुरतः आगतः पिता दृश्यते इति मया उच्यते पिता दृश्यते पितरं पश्यामि इति वदामि वस्तुगत्या पितरम् अहं पश्यामि इत्यस्य कोऽर्थः पितृत्वेन रूपेण पश्यामि इति वक्तुं शक्यते वा न वक्तुं शक्यते यतोहि पितृत्वं नाम किं पितृत्वं नाम
पुत्र जनकत्वे सति पुत्र जनकत्वम् इति न अपत्य जनकत्वे सति पुंस्त्वम् इति वक्तव्यम् पितृत्वं नाम अपत्य जनकत्वे सति पुंस्त्वम् तर्हि अपत्य जनकत्वे सति पुंस्त्वम् इति यत् पितृत्वम् अस्ति तादृश पितृत्व विशिष्ट रूपेण सः इन्द्रियवेद्यो भवति वा अवश्यं न भवति तर्हि कः अभिप्रायः इत्युक्ते मनुष्यत्वेन रूपेण दृश्यमानः सः पुरुषः पिता इति अहं जानामि इत्यर्थः समीचीनं वा मनुष्यत्वेन रूपेण सः इन्द्रियवेद्यः यतोहि मनुष्यत्वजातिः इन्द्रियेण अभिव्यज्यते तादृशं शरीरं यदा दृश्यते तदा मनुष्यत्वजातिरभिव्यज्यते तत्र विद्यमानं पितृत्वम् इन्द्रियसन्निकर्षयोग्यं न मनुष्यत्वं तु इन्द्रियसन्निकर्षयोग्यम् इन्द्रिययोग्यं भवति एवञ्च एक एव पुरुषः मनुष्यत्वेन रूपेण दृश्यते पितृत्वेन रूपेण न दृश्यते न दृश्यते इति वक्तव्यम् एवं लोकव्यवहारस्य अर्थः योजनीयः अतः पितरं पश्यामि इति कथयन्नपि किम् अभिप्रैति मनुष्यत्वेन रूपेण मम पुरतः विद्यमानः पिता इति जानामि इत्यभिप्रायः एवं रूपेण सहस्रं व्यवहाराः लोके कर्तव्याः भवन्ति तस्मात् तद्वदेव मनः इन्द्रियं मनोरूपम् इन्द्रियं प्रत्यक्षम् इत्यपि वक्तव्यं न प्रत्यक्षम् इत्यपि वक्तव्यम् उभयमपि वदामः इन्द्रियत्वेन रूपेण न प्रत्यक्षं मनस्त्वेन रूपेण प्रत्यक्षम् मनस्त्वेन रूपेण इत्यस्य कोऽर्थः सुखित्वेन दुःखित्वेन रागित्वेन द्वेषित्वेन इत्यर्थः यदा अहं रागवान् अहं रागी अहं सुखी अहं दुःखी इत्येवं वदामः तदानीं दुःखं सुखम् इति एते सर्वे अन्तःकरणस्य परिणामाः इति शास्त्रेण बोध्यन्ते अन्तःकरणस्य परिणामो वा अन्यत् पदार्थान्तरं वा इति वयम् इदं सर्वं न प्रत्यक्षम् अस्माकं किन्तु शास्त्रेण बोधितं स्वीकुर्मः स्वीकृत्य यदा निरूपयामः तदानीम् एतावत्तु जानीमः सुखित्वेन रूपेण किमपि वस्तु मया अनुभूयते इति तत् किम् इति न जानीमः यद्यपि तथापि सुखित्वेन दुःखित्वेन रूपेण कश्चित् पदार्थः मम अनुभवसिद्धो वर्तते सः कः पदार्थः इति तु शास्त्रेणैव बोधनीयम् आत्मा वा मनो वा इत्यादि तदा शास्त्रं बोधयति एतत् सर्वं मन एव इति अस्तु अङ्गीकुर्मः तस्मात् इदमेव मनस्त्वेन रूपेण इत्यस्य अर्थः सुखित्वेन दुःखित्वेन मनोविकारवत्त्वेन इत्यर्थः मनोविकार यद्यपि सः मनोविकार इति न जानीमः तथापि पूर्वोक्तरीत्या ज्ञातुं शक्यते इत्येतत् सर्वं मनसि कृत्वा मनस्त्वेन रूपेण तत् प्रत्यक्षम् इति वयं स्वीकुर्मः इति तत्र समाधानं जातम् एवं रूपेण विभज्य समाधानं वक्तव्यं भवति बहुत्र अन्यदपि शास्त्रीयमुदाहरणं वदामि ब्रह्म शास्त्रेण निरूप्यमाणं ब्रह्म अस्ति खलु ब्रह्मतत्त्वं ब्रह्मतत्त्वम् इन्द्रिययोग्यं वा न वा किम् उत्तरमुच्यते ब्रह्मतत्त्वम् इन्द्रिययोग्यं वा न वा इन्द्रिययोग्यं न इति शास्त्रेण उच्यते पराञ्चिखानि वितृणत् स्वयंभू तस्मात् परान् पश्यति नान्तरा इत्यादि परन्तु इन्द्रिययोग्यम् इत्यपि निरूपयितुं शक्यते कथम् इत्युक्ते रूपभेदेन इन्द्रिययोग्यं न इत्यस्य कोऽर्थः अखण्ड अपरिच्छिन्न आनन्दरूपेण ब्रह्म इन्द्रिययोग्यं न सद्रूपेण इन्द्रिययोग्यं भवति इति अवश्यम् अङ्गीकर्तव्यम् यतोहि अस्माकं सिद्धान्तरीत्या लोके यत्किञ्चित् सत् सदिति भासते तत्र सदिति भासमानः अंशः ब्रह्मैव इत्यङ्गीकृतमस्ति तर्हि सङ्घटः इति चक्षुषा अवगम्यते किल तच्च सद्रूपं किं तत् ब्रह्मैव तर्हि ब्रह्मणः इन्द्रियवेद्यत्वं वक्तव्यं तस्मात् ब्रह्म इन्द्रियवेद्यं वा इति पृष्टे सद्रूपेण इन्द्रियवेद्यम्
अखंड आनंदरूपेण इंद्रियवेद्यं न इति वक्तुं शक्यते। एवञ्च एवं विधानि समाधानानि तत्र तत्र कर्तव्यानि भवन्ति, अत्रापि तथैव क्रियते इति तं विषयं परिसमापयामः। परिसमाप्य अग्रे अद्यतनं विषयं प्रविशामः। अद्य इदानीं प्रत्यक्षप्रक्रियायां वयं प्रविशामः। तत्र न चैवं मनसः अनिन्द्रियत्वे सुखादिप्रत्यक्षस्य साक्षात्त्वं न स्यात् इन्द्रियाजन्यत्वात् इति प्रश्नः पीठिकारूपेण प्रदर्शितः ग्रन्थकारेण। किं प्रश्नम्? मनसः इन्द्रियत्वं नास्ति इति भवता उच्यते, इत्युक्ते ग्रन्थकारेण तथैव खलु उक्तं। तदादाय प्रश्नः, मनसः इन्द्रियत्वं नास्ति इति भवता निरूप्यते, तर्हि सुखादिज्ञानम् इन्द्रियजन्यम् इति भवता वक्तुं न शक्यते, यतोहि सुखादिज्ञानस्य इन्द्रियजन्यत्वं वक्तव्यं चेत् मनसः इन्द्रियत्वं स्वीकृत्यैव तद्वक्तव्यं, तच्च भवता वक्तुं न शक्यते इति कृत्वा सुखज्ञानं प्रत्यक्षम् इति कथं स्यात्? इन्द्रियजन्यज्ञानं किल प्रत्यक्षम् इति प्रश्नः। तत्र समाधानमुच्यते, एवं नास्ति, मम मते एवं नास्ति, भवन्मते तथा अस्ति चेत् भवान् पश्यतु, मम मते इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति प्रत्यक्षस्य लक्षणं नाङ्गीक्रियते। इन्द्रियजन्यं भवति चेत् ज्ञानं प्रत्यक्षं भवति, नास्ति इति न, परन्तु इन्द्रियजन्यं न भवति चेदपि कदाचित् प्रत्यक्षम् इति वक्तव्यं वर्तते। अस्माकं मतानुसारेण वक्ष्यमाणरीत्या शब्दजन्यज्ञानस्यापि प्रत्यक्षत्वं व्यवह्रियते, अनुपलब्धिप्रमाणजन्यस्यापि ज्ञानस्य प्रत्यक्षत्वं व्यवह्रियते इत्येवं रीत्या सर्वत्र इति न। यद्यपि सर्वं शब्दजन्यं ज्ञानं सर्वं प्रत्यक्षम् इति न वदामः, इन्द्रियजन्यज्ञानमपि सर्वांशेन प्रत्यक्षम् इति न वदामः, इन्द्रियजन्यत्वम् अस्ति, परन्तु तस्मिन् ज्ञाने कश्चन अंशः प्रत्यक्षो न इत्यपि अस्ति। एवञ्च इन्द्रियजन्यत्वम् इति प्रत्यक्षत्वस्य प्रयोजकं न, प्रत्यक्षत्वस्य प्रयोजकं न, कोऽर्थः? प्रत्यक्षत्वस्य प्रयोजकं न इत्युच्यते चेत् कोऽर्थः? ज्ञानम् इन्द्रियजन्यम् इति कृत्वा प्रत्यक्षम् इति न वदामः इत्यर्थः। तर्हि किमिति कृत्वा ज्ञानं प्रत्यक्षम् इति वदन्ति भवन्तः इति वक्तव्यम्? एकं ज्ञानं प्रत्यक्षज्ञानं वा परोक्षज्ञानं वा इति पृष्टे तन्निरूपणीयं किल शास्त्रेण। इन्द्रियजन्यम् इति कृत्वा प्रत्यक्षज्ञानमिति न वदन्ति यदि, तर्हि किमिति कृत्वा प्रत्यक्षज्ञानमिति वदन्ति इति शङ्का कर्तव्या भवति। तदानीम् उच्यते, समाधानं वक्तव्यं, तदर्थं प्रश्नमुत्थापयन्ति प्रथमतः सिद्धान्ते प्रत्यक्षत्वप्रयोजकं किमिति चेत्। उत्तरं वक्तव्यम्। उत्तरकथनात् पूर्वम् एकं विकल्पं प्रददाति। किं ज्ञानगतस्य प्रत्यक्षत्वस्य प्रयोजकं पृच्छसि उत विषयगतस्य प्रत्यक्षत्वस्य प्रयोजकं पृच्छसि? अस्य कोऽर्थः, ज्ञानगतस्य प्रत्यक्षत्वस्य प्रयोजकं पृच्छसि वा अथवा विषयगतस्य प्रत्यक्षत्वस्य प्रयोजकं पृच्छसि वा इत्यस्य प्रश्नस्य कोऽर्थः इति चेत्, किमर्थम् एवं विकल्पः कर्तव्यः इत्येतत् सर्वं वक्तव्यं। तत्र सरलतया मया उच्यते, प्रत्यक्षविषयस्य लक्षणं किं, प्रत्यक्षज्ञानस्य लक्षणं किम् इति प्रश्नाभिप्रायः। ज्ञानगतप्रत्यक्षत्वप्रयोजकं किम् इति चोद्यस्य अर्थः प्रत्यक्षज्ञानस्य लक्षणं किम् इति, एवं विषयगतस्य प्रत्यक्षत्वस्य प्रयोजकं किम्
इति प्रश्नस्य अर्थः प्रत्यक्षविषयस्य प्रयोग लक्षणं किम् इति पश्यन्तु लोके इदमेकं प्रत्यक्षज्ञानं न परोक्षज्ञानं इति व्यवहारो वर्तते एवमेव अयं मम पुरतो विद्यमानः पदार्थः प्रत्यक्षविषयः न तु परोक्षविषयः इति विषयमादायापि व्यवहारो वर्तते मम पुरतो विद्यमानं पुस्तकं प्रत्यक्षविषयो वा परोक्षविषयो वा प्रत्यक्षविषयः इत्यवश्यं वक्तव्यम् उच्यते च तेन किं ज्ञायते प्रत्यक्षत्वम् इत्ययं धर्मः विषयनिष्ठतया अपि व्यवह्रियते इति ज्ञायते यतोहि पुस्तकं प्रत्यक्षविषयः इत्युक्तं खलु कुतः एवमुच्यते पुस्तके प्रत्यक्षत्वमस्ति तर्हि विषये प्रत्यक्षत्वमस्ति इति कृत्वा पुस्तकं प्रत्यक्षविषयः इति वदामः एवमेव इदं प्रत्यक्षज्ञानं न परोक्षज्ञानम् इत्यपि वदामः तत् कुतः ज्ञाने प्रत्यक्षत्वमस्ति इति कृत्वा तर्हि ज्ञानेऽपि प्रत्यक्षत्वं व्यवह्रियते विषयेऽपि प्रत्यक्षत्वं व्यवह्रियते इदं प्रत्यक्षज्ञानम् अयं प्रत्यक्षविषयः इत्येवं रीत्या तदनुसारेण तयोः प्रयोजकं किम् इति विभज्यैव वक्तव्यम् इति अत्र ग्रन्थकारस्य आशयः प्रयोजकम् इत्युक्ते धर्मं स्वीकृत्य तस्य प्रयोजकं किम् इति प्रष्टव्यं लक्षणम् इति शब्दः यदा प्रयुज्यते तदा साक्षात् धर्मिणं स्वीकृत्य प्रष्टव्यं नाम प्रत्यक्षज्ञानस्य किं लक्षणम् ज्ञानगतप्रत्यक्षत्वस्य किं प्रयोजकम् पूर्वं मया उक्तं खलु कश्चन पिता कश्चन मनुष्यः पिता भवति कश्चन पिता न भवति मनुष्यः यदि पुत्रं जनयति तर्हि पिता भवति यदि न भवति न जनयति तर्हि पिता न भवति इति खलु तर्हि मनुष्ये पितृत्वम् इति कश्चन धर्मः अस्ति पुरुषे अस्ति पुरुषे विद्यमानस्य पितृत्वस्य प्रयोजकं किम् पुरुषगतपितृत्वप्रयोजकं किम् इति पृष्टे किं वक्तव्यं पुत्रजनकत्वं पुत्रजनकत्वे सति पुंस्त्वम् इति वक्तव्यम् इदमेव वक्तव्यं पितुः लक्षणं किम् इति पृष्टेपि तदेव वक्तव्यम् एवञ्च पितुः लक्षणं किम् इति वा प्रष्टुं शक्यते मनुष्यगतपितृत्वप्रयोजकं किम् इत्यपि वक्तुं प्रष्टुं शक्यते उत्तरं तु समानं पुंस्त्वे सति अपत्यजनकत्वम् इति तद्वदेव प्रत्यक्षज्ञानस्य लक्षणं किम् इत्यपि प्रष्टुं शक्यते ज्ञानगतप्रत्यक्षत्वप्रयोजकं किम् इत्यपि प्रष्टुं शक्यते उत्तरं समानं भवति एवमेव विषयगतप्रत्यक्षत्वप्रयोजकं किम् इत्यपि प्रष्टुं शक्यते प्रत्यक्षविषयस्य किं लक्षणम् इत्यपि प्रष्टुं शक्यते उत्तरं तु समानं भवति एवञ्च एतावता प्रश्नस्य अभिप्रायः मया विवृतः इदानीं तस्य समाधानं वक्तव्यं खलु ग्रन्थकारः वदति आद्ये प्रमाणचैतन्यस्य विषयावच्छिन्नचैतन्याभेद इति भूमः इमां पङ्क्तिं वयम् एवमेव व्याख्यातुं न प्रभवामः प्रथमत एव तथैव अर्थः उच्यते चेत् नावगन्तुं शक्यते तस्मात् काचन पीठिका वक्तव्या भवति ताम् उक्त्वा यदा इदम् उच्यते तदा सरलतया अवगन्तुं शक्यते इति चिन्तयामि किञ्चित्तु काठिन्यं तु अत्र भवत्येव यतः कश्चन सूक्ष्मः अयं विषयः तथापि यथाशक्ति सरलतया निरूपयितुं यत्नं करोमि प्रथमतः
अस्य चोद्यस्य नैयायिकः किम् उत्तरं वदेत् इति चिन्तनीय। नैयायिकस्य सकाशे एवं पृष्टं चेत् सः किं वदेत्? तदेव अस्माभिः स्वीकर्तुं शक्यते वा? यदि स्वीकर्तुं न शक्यते तर्हि कुत्र कुत्र परिवर्तनं कर्तव्यं स्यात् इति चिन्तनीयम्। प्रत्यक्षज्ञानस्य लक्षणं किम् इति पृच्छतु। नैयायिकः किं वदति? किं नाम प्रत्यक्षज्ञानम्? इन्द्रियसन्निकर्षं जन्यं ज्ञानं प्रत्यक्षम् इति वदति। तर्हि इन्द्रियसन्निकर्षजन्यत्वे सति ज्ञानत्वं प्रत्यक्षज्ञानस्य लक्षणम् इति वदति। तर्हि ज्ञानगतप्रत्यक्षत्वप्रयोजकं किं नैयायिकमते? इन्द्रियसन्निकर्षजन्यज्ञानत्वम् इति वक्तव्यम्। विषयगतप्रत्यक्षत्वप्रयोजकं किं? तत् पृथक् निरूपणीयं नास्ति। यतः ज्ञानगतप्रत्यक्षत्वप्रयोजकं निरूपितं चेत् तदादायैव विषयगतप्रत्यक्षत्वप्रयोजकमपि निरूपयितुं शक्यते। स्वातन्त्र्येण निरूपणीयं नास्ति इति नैयायिकाः। तथा च विषयगतप्रत्यक्षत्वप्रयोजकं किं नैयायिकमते? इन्द्रियसन्निकर्षजन्यज्ञानविषयत्वम् इति। इत्युक्ते विषयपर्यन्तं यथा आगच्छेत् तथा निर्देष्टव्यं तावदेव। किं नाम प्रत्यक्षज्ञानम्? इन्द्रियसन्निकर्षजन्यं ज्ञानम्। को नाम प्रत्यक्षविषयः? इन्द्रियसन्निकर्षजन्यज्ञानविषयः। तर्हि किं नाम प्रत्यक्षविषयत्वम्? इन्द्रियसन्निकर्षजन्यज्ञानविषयत्वम्। किं नाम प्रत्यक्षज्ञानत्वम्? इन्द्रियसन्निकर्षजन्यज्ञानत्वम्। समाप्तम्। तर्हि युष्माभिरपि तथैव निरूपणीयम्। किमर्थं ज्ञानगतप्रत्यक्षत्वप्रयोजकं पृथक् विषयगतप्रत्यक्षत्वप्रयोजकं पृथक् पृथक् किमर्थं निरूप्यते? प्रत्यक्षज्ञानं नाम किम् इति निरूपितं चेत् तादृशज्ञानस्य यो विषयः सः प्रत्यक्षविषयः। समाप्तं। लाघवेन तथैव किल वक्तव्यम्? यद्यपि नैयायिकोक्तं लक्षणं भवन्तो न स्वीकुर्वन्ति, मास्तु, यत्किञ्चित् वक्तव्यं किल अग्रे, किं नाम प्रत्यक्षज्ञानम् इति? तदुच्यताम्। उक्त्वा किं क्रियताम्? प्रत्यक्षज्ञानं नाम एतादृशं ज्ञानं प्रत्यक्षज्ञानम् इत्युक्त्वा तस्य ज्ञानस्य यो विषयः सः प्रत्यक्षविषयः इत्युच्यते चेत् पर्याप्तं किल? तर्हि प्रत्यक्षविषयस्य लक्षणं पृथक् किमर्थं निरूप्यते? अथवा विषयगतप्रत्यक्षत्वप्रयोजकं पृथक् किमर्थं निरूप्यते इति शङ्का भवति। तत्र समाधानम् आदौ एव उच्यते। अस्माकं मते वक्ष्यमाणरीत्या प्रत्यक्षज्ञानस्य यो यो विषयः स सर्वोऽपि प्रत्यक्षः इति नास्ति। यदि तथा स्यात् तर्हि भवदुक्तरीत्या वक्तुं शक्यते प्रत्यक्षज्ञानस्य लक्षणं निरूप्य तस्य यो विषयः सः प्रत्यक्षविषयः इति वक्तुं शक्यमासीत्। परन्तु अस्माकं तथा नियमो नास्ति। प्रत्यक्षज्ञानस्य यो यो विषयः स सर्वोऽपि प्रत्यक्षः इति नास्ति। कथम् इति वदामि। पर्वतो वह्निमान् इति एकं ज्ञानं स्वीकुर्मः। इदम् एकं ज्ञानम्। अत्र वह्निः अनुमानप्रमाणेन भासते। वह्निस्तु मम प्रत्यक्षो नास्ति, पर्वतं पश्यामि, वह्निम् अनुमिनोमि, एतादृशं स्थलम्। इदं तु ज्ञानम् एकम्। पर्वतेन सह चक्षुरिन्द्रियसन्निकर्षो वर्तते, वह्निना सह चक्षुरिन्द्रियसन्निकर्षो नास्ति। वह्निस्तर्हि कथं भासते इत्युक्ते व्याप्तिबलात् भासते। तर्हि इदम् एकं ज्ञानं वा ज्ञानद्वयं वा? इत्युक्ते एकमेव ज्ञानम्। इदं प्रत्यक्षज्ञानं वा परोक्षज्ञानं वा?
तदानीम् एकम् उत्तरं नास्ति। इदं प्रत्यक्षज्ञानं वा परोक्षज्ञानं वा इति अद्वैतिनां सकाशे पृष्टे एकम् उत्तरं नास्ति। इदं ज्ञानं पर्वतांशे प्रत्यक्षं मन्यंशे अनुमितिः इति उत्तरं दीयते। तथा च पर्वतांशस्य चक्षुरिन्द्रियसन्निकृष्टस्य प्रत्यक्षं भासमानस्य इत्युक्ते पर्वतांशं प्रत्यक्षतया भासमानं पर्वतांशम् आदाय इदं ज्ञानं प्रत्यक्षज्ञानम् इत्यपि वक्तुं शक्यते। वह्निम् आदाय अनुमितिः इत्यपि वक्तुं शक्यते। एकमेव ज्ञानं पर्वतांशे प्रत्यक्षं वह्न्यंशे अनुमितिः इत्युक्ते कोऽर्थः पर्वतो वह्निमान् इति एकमेव ज्ञानं पर्वतांशमादाय प्रत्यक्षमित्यपि उच्यते वह्न्यंशमादाय अनुमितिः इत्यपि उच्यते। तर्हि इदं ज्ञानं प्रत्यक्षज्ञानं भवति वा इति पृष्टे प्रत्यक्षज्ञानं भवति पर्वतः प्रत्यक्षः खलु। तथा च प्रत्यक्षज्ञानस्य यो विषयः सः प्रत्यक्षः इति यदि उच्यते तर्हि वह्नौ अतिव्याप्तिः वह्नौ अतिव्याप्तिः स्यात्। वह्निस्तु न प्रत्यक्षः परन्तु प्रत्यक्षज्ञानस्य विषयो भवति। इदमेकमेव ज्ञानं किल। तस्मात् प्रत्यक्षज्ञानविषयत्वं विषयगतप्रत्यक्षत्वप्रयोजकम् इति अस्मन्मतरीत्या वक्तुं न शक्यते। नैयायिकमतरीत्या वक्तुं शक्यते। नैयायिकमते तु एकं ज्ञानम् एकांशमादाय प्रत्यक्षम् अपरांशमादाय अनुमितिः इति रीतिः नाङ्गीक्रियते। यदि तथा अङ्गीक्रियेत तर्हि एकस्मिन् ज्ञाने प्रत्यक्षत्वं परोक्षत्वम् इति धर्मद्वयं समाविशति इति कृत्वा साङ्कर्यदोषवशात् प्रत्यक्षत्वपरोक्षत्वयोः जातित्वं न स्यात्। अस्माकं मतरीत्या तयोः जातित्वं नापेक्ष्यते। साङ्कर्यस्य दोषत्वं वा नापेक्ष्यते इत्येवं बहुधा परिहारस्सम्भवति इति कृत्वा अस्माकं निरूपणरीतिः एवं नास्ति। एकस्मिन् ज्ञाने प्रत्यक्षत्वं परोक्षत्वं द्वयोः समावेशः इष्यते। एवञ्च एकमेव ज्ञानम् एकं विषयमादाय प्रत्यक्षम् अपरं विषयमादाय परोक्षम् इति वक्तुं ये प्रवृत्ताः सन्ति वादि अद्वैतिनः तेषां प्रक्रिया यदा वक्तव्या तदा ज्ञानगतप्रत्यक्षत्वप्रयोजकं विषयगतप्रत्यक्षत्वप्रयोजकञ्च पृथग् एव निरूपणीयम् इति कृत्वा पृथक् पृथक् चोद्यम् उत्थापितमस्ति इति सम्यगवधारणीयम्। इदानीं निरूपणं करिष्यामः। ज्ञानगतप्रत्यक्षत्वप्रयोजकं किम्, विषयगतप्रत्यक्षत्वप्रयोजकं किम् इति वक्तव्यं पृथगेव वक्तव्यम् इत्युक्तम्। तत्र ज्ञानगतप्रत्यक्षत्वप्रयोजकं कथं निरूपयामः? तस्यैव निरूपणम् आरब्धं वस्तुगत्या। प्रत्यक्षप्रमाचात्र चैतन्यमेव इति ह्यः एव उक्तम्। चैतन्यमेव इत्युक्ते आत्मचैतन्यम् अथवा ब्रह्मचैतन्यं किमपि वक्तव्यम्। आत्मस्वरूपभूतं चैतन्यमेव प्रमा चेत् प्रत्यक्षप्रमा इति कुतः उच्यते? परोक्षप्रमापि चैतन्यमेव किल। परोक्षप्रमापि सर्वमपि ज्ञानं चैतन्यमेव इति अद्वैतिनां सिद्धान्तः श्रुतः मया। इदानीं प्रत्यक्षप्रमा चैतन्यमिति कुतः उच्यते? परोक्षप्रमापि चैतन्यमेव खलु इति एकः प्रश्नः कर्तव्यः। किं वक्तव्यं समाधानम्? सत्यं, परोक्षप्रमापि चैतन्यमेव। तथापि प्रत्यक्षप्रमा चैतन्यं, चैतन्यं प्रत्यक्षप्रमा इति विशिष्य कथनस्य कः अभिप्रायः इति चेत् इदम् आत्मचैतन्यमस्ति किल, तत् स्वरूपेण प्रत्यक्षप्रमेयैव भवति, परोक्षप्रमा न भवति। तर्हि परोक्षप्रमा इति कुतः उच्यते इत्युक्ते विषयमादाय। विषयस्य परोक्षत्वे
इदमेव चैतन्यं परोक्षप्रमा इत्युच्यते। यथा पर्वतो वह्निमान् इत्येकं ज्ञानम् इदं किं चैतन्यमेव वृत्त्यभिव्यक्तं चैतन्यमेव इदं। तत्र वृत्तिद्वयमस्ति, वह्निविषयिणी एका वृत्तिः, पर्वतविषयिणी अपरा वृत्तिः। तत्र पर्वतविषयिणीं वृत्तिमादाय इदं चैतन्यं तद्वृत्त्यभिव्यक्तं चैतन्यं प्रत्यक्षप्रमा इत्युच्यते। वस्तुगत्या स्वरूपेणापि प्रत्यक्षप्रमा इति उच्यते। वह्निविषयकवृत्तिमादाय परोक्षप्रमा इति उच्यते। एवञ्च चैतन्यं स्वरूपेण तु प्रत्यक्षप्रमा इत्येव वक्तव्यम्, यतोहि चैतन्यं स्वप्रकाशम् अपरोक्षं स्वप्रकाशमस्ति इति कृत्वा ग्रन्थकारेण तथा उक्तम्। परन्तु इदानीम् अस्माकं कर्तव्यं किमस्ति, एवं रूपेण सामान्यतः न वक्तव्यम्। प्रत्यक्षप्रमा परोक्षप्रमा का इति अनयोः प्रत्यक्षज्ञानं परोक्षज्ञानम् इति अनयोः विभागकर्तव्यः, विभज्यनिरूपणं कर्तव्यं। तत्र ग्रन्थकारस्तु आदौ प्रमा इत्यंशं परित्यज्यैव निरूपयति, प्रयोजकद्वयमपि निरूपयति, तत्र प्रमात्वम् इत्यंशं परित्यज्य निरूपयति। इत्युक्ते ज्ञानम् इत्यंशं स्वीकृत्य, एकं ज्ञानं प्रत्यक्षज्ञानमिति कदा उच्यते, परोक्षज्ञानमिति कदा उच्यते इत्यत्र इत्येतत् विभज्य प्रदर्शयति ग्रन्थकारः। तदेव प्रयोजकं स्वीकृत्य तस्य प्रमा वा भ्रमो वा इति तु प्रमालक्षणं घटयित्वा वक्तव्यं तावदेव। इत्युक्ते प्रत्यक्षत्वप्रयोजकं यन्निरूपितं तेन सह अबाधितविषयकत्वम् अनधिगत अबाधितविषयकत्वम् इत्यपि एकं विशेषणं दीयते चेत् तत् प्रत्यक्ष प्रमायाः लक्षणं भविष्यति तावदेव। एवञ्च ज्ञानम् इति सामान्यतः आदाय ग्रन्थकारः निरूपयितुम् आरभते। किं नाम प्रत्यक्षज्ञानं, को नाम प्रत्यक्षविषयः इति निरूप्यते। तत्र यदुक्तं ततः एव आरम्भं कुर्मः। प्रत्यक्षप्रमा चैतन्यमेव इति एवमुक्ते झटिति एकः प्रश्नः जातः, तर्हि प्रत्यक्षप्रमा यदि चैतन्यमेव तर्हि प्रत्यक्षप्रमा जायते इति कथमुच्यते इति शङ्का जाता। तदानीं परिष्कारः कृतः। सत्यं केवलं चैतन्यं, शुद्धं चैतन्यं प्रत्यक्षज्ञानम् इति नोच्यते, किन्तु वृत्त्यवच्छिन्नचैतन्यं, वृत्त्यवच्छिन्नचैतन्यं प्रत्यक्षज्ञानम् इत्युक्तं। का नाम वृत्तिः इत्युक्ते अन्तःकरणस्य परिणामः इति व्याख्यानं कृतम्। तथा च अन्तःकरणवृत्त्यवच्छिन्नचैतन्यमेव प्रत्यक्षप्रमा इत्युच्यते। इदानीं प्रत्यक्षज्ञानं जायते, प्रत्यक्षप्रमा इत्यपि मास्तु, प्रत्यक्षज्ञानमित्येव सामान्यतः, भ्रमोऽपि तथैव वृत्त्यवच्छिन्नचैतन्यमेव। इदानीम् अन्तःकरणवृत्त्यवच्छिन्नचैतन्यं प्रत्यक्षज्ञानम् इत्युक्तं खलु, तर्हि पूर्वोक्तप्रश्नस्य परिहारो जातः। यतः अन्तःकरणवृत्तिर्जायते, जायमाना इयम् अन्तःकरणवृत्तिः चैतन्ये तादात्म्येन अभ्यस्ता वर्तते इति कृत्वा वृत्तिर्यदा जायते तदा ज्ञानं जायते, चैतन्यं जायते इति अस्माकं बुद्धिर्भवति। वृत्तेर्जायमानत्वात् वृत्त्यवच्छिन्नं चैतन्यं जायते इति अस्माकं बुद्धिः भवति इति कृत्वा प्रत्यक्षज्ञानम् उत्पन्नम् इति अनुभवः अस्माभिः उपपादयितुं शक्यते इत्युक्तम्। इदानीम् अत्र किञ्चित् परिष्कारादिकम् इतः परं कर्तव्यं। तदर्थं प्रथमतः प्रत्यक्षज्ञानस्य परोक्षज्ञानस्य च कथं भेदः, अस्माकं रीत्या तत्र का प्रक्रिया
इति प्रथमतः निरूपणं कृत्वा अनन्तरं तां प्रक्रियाम् अनुसृत्य वयं प्रयोजकस्य स्वरूपं निरूपयिष्यामः। नैयायिकैः प्रत्यक्षस्थले का प्रक्रिया उच्यते? आत्मा मनसा संयुज्यते, मन इन्द्रियेण इन्द्रियमर्थेन ततः प्रत्यक्षम् इति उच्यते। आत्मा मनसा संयुज्यते इति विशिष्य न वक्तव्यं, तत् सर्वदा अस्ति एव। आत्ममनस्संयोगस्तु सर्वदा अस्ति। मन इन्द्रियेण इति उक्तं, मनसः कस्यचित् इन्द्रियेण सह, केनचित् इन्द्रियेण सह सम्बन्धो भवति, इन्द्रियस्य अर्थेन सह सन्निकर्षो भवति, ते च सन्निकर्षाः अनेकविधाः वर्तन्ते। तत्र विषयस्य स्वभाव, विषयः कीदृशः इति दृष्ट्वा तदनुसारेण संयोग संयोगो वा संयुक्तसमवायो वा इति वक्तव्यम्। एवं रूपेण यदा इन्द्रियस्य विषयेण सह संयोगो संयोगो वा समवा संयुक्तसमवायो वा भवति, सन्निकर्षो भवति, तदानीं प्रत्यक्षज्ञानं जायते इति नैयायिकाः वदन्ति। इदं तु सर्वे जानन्ति एव। अस्माभिः किमुच्यते इत्युक्ते इन्द्रियजन्यप्रत्यक्षस्थले इदं सर्वम् अस्ति एव, इन्द्रियजन्यप्रत्यक्षस्थले एवमेव अस्ति। किञ्चित् अधिकं वक्तव्यं, किम् अधिकं वक्तव्यं? नैयायिकैः यावदुक्तं तत्तु तथैव स्वीक्रियते, स्वीकुर्मः। स्वीकृत्य इतोप्यधिकं किञ्चित् वक्तव्यमस्ति, यतोहि अस्माकं मते श्रुतिः यथा उपदिशति तथा स्वीकर्तव्यं खलु। स्वयं कल्पना न क्रियते। श्रुतिः किमुपदिशति, वेदान्तवाक्यं किमुपदिशति इत्युक्ते वेदान्तवाक्यं ज्ञानं नाम चैतन्यम् इति उपदिशति। चैतन्यमेव ज्ञानम्, आत्मनि जायमानः कश्चन गुणो न, आत्मचैतन्यमेव ज्ञानम् इत्युपदिशति। तदेव विषयप्रकाशकम् इत्यपि उपदिशति। यत् विषयं प्रकाशयति तदेव खलु ज्ञानं नाम। विषयं कः प्रकाशयति? चैतन्यमेव विषयं प्रकाशयति, आत्मचैतन्यमेव विषयं प्रकाशयति। तमेव भान्तम् अनुभाति सर्वं, तस्य भासा सर्वमिदं विभाति इति श्रुतिः अस्ति। चैतन्यप्रकाशेन सर्वोऽप्ययं प्रपञ्चः प्रकाशते इति उक्तमस्ति। इदं तु स्वीकर्तव्यं भवति, तदनुसारेण प्रक्रिया वक्तव्या। एवञ्च कथं वक्तव्यम् इत्युक्ते, चैतन्यस्य अभिव्यञ्जिका काचन अन्तःकरणवृत्तिर्जायते इति वक्तव्यम्। विषयः यदा इन्द्रियेण सन्निकृष्यते, चक्षुरिन्द्रियं वा श्रोत्रेन्द्रियं वा यदा उद्घाट्यते, अथवा चक्षुरिन्द्रियं स्वीकुर्मः इदानीं, चक्षुरिन्द्रियं यदा उद्घाट्यते तदा किं किं भवति? मनसः चक्षुरिन्द्रियेण सम्बन्धो वर्तते इत्येव न, मनसः विषयेण सह साक्षात् सम्बन्धो वर्तते इति अस्माकं मते विशेषः। नैयायिकमते मनसः चक्षुरिन्द्रियेण सहैव सम्बन्धः, बाह्येन विषयेण सह साक्षात् सम्बन्धो नास्ति। अस्माकं मते मनसः विषयेण सह साक्षात् सम्बन्धो विद्यते इति एकः विशेषः। तथा च चक्षुरिन्द्रियेण पुरतो विद्यमानविषयस्य सम्बन्धः यदा भवति, मम पुरतः पुस्तकमस्ति, एतेन पुस्तकेन सह चक्षुरिन्द्रियस्य संयोगः यदा भवति तदा किं जायते इति चेत्, चक्षुरिन्द्रियद्वारा मम मनः अथवा अन्तःकरणं बहिरागत्य पुस्तकरूपविषयाकारेण परिणमते इति स्वीक्रियते। पुस्तकाकारेण मनसः कश्चन परिणामः स्वीक्रियते, अन्तःकरणस्य परिणामः स्वीक्रियते। अयमेव परिणामः पूर्वं
वृत्तिः इति उक्तः। किमर्थम् एतादृशपरिणामः स्वीक्रियते इत्युक्ते तदपि ह्यः सूचितमेव चैतन्यस्य अभिव्यक्त्यर्थम् इति समाधानम्। चैतन्यमेव खलु विषयस्य प्रकाशकम्, तदिदानीमेव मया उक्तम्, चैतन्यमेव विषयस्य प्रकाशकम्। किं चैतन्यम् इत्युक्ते यस्मिन् चैतन्ये विषयः आरोपितः अस्ति तदेव चैतन्यं विषयस्य प्रकाशकम् इति ज्ञातव्यम्। किमिदमुच्यते इत्युक्ते एतत् ज्ञानाय अद्वैतिनां सिद्धान्तः आदौ साररूपेण ज्ञातव्यः। अद्वैतिनां सिद्धान्ते प्रपञ्च सर्वोऽपि मिथ्या, दृश्यं सर्वं मिथ्या। दृश्यं नाम सर्वोऽपि प्रपञ्चः मिथ्या, चैतन्यमेव सत्यं परमार्थसत्यम् इति एकमेव अद्वितीयम् इत्यादि श्रुतिबलात् अङ्गीकृतमस्ति। एवञ्च यत् परमार्थसत्यं चैतन्यमस्ति तत् स्वयं प्रकाशं वर्तते, तेन स्वप्रकाशेन चैतन्येन मिथ्याभूतः प्रपञ्चः भासते इति स्वीकृतमस्ति। प्रपञ्चः मिथ्या इत्यस्य कः अर्थः इति चेत् परमार्थतया नास्ति इत्यर्थः, पारमार्थिकसत्यो न इत्यर्थः। किन्तु कः भवति सत्यः इति लोके प्रतीयते खलु, पुरतः सर्वं विद्यते इति प्रतीयते खलु, इत्युक्ते सत्यं प्रतीयते, तदर्थं पारमार्थिकं सत्यम् इति वक्तव्यं नास्ति, किन्तु व्यावहारिकसत्यः इति वक्तव्यम्। प्रपञ्चः व्यावहारिकसत्यः, पुरतो भासमानः अयं प्रपञ्चः व्यावहारिकसत्यः, अस्माकं व्यवहाराय व्यावहारिकं सत्यत्वं पर्याप्तं, पारमार्थिकं सत्यत्वं नापेक्ष्यते इति अद्वैतिनां सिद्धान्तः। तथा च प्रपञ्चस्य व्यावहारिकं सत्यत्वम् अङ्गीकृतं चेदपि प्रपञ्चः मिथ्या इत्यपि स्वीकृतं खलु, अत एव मिथ्या इत्युच्यते, पारमार्थिकं सत्यं न इत्युक्ते मिथ्या इत्युच्यते। यत् मिथ्या तत् कुत्रचित् आरोपितं भवति, यतः परमार्थतो नास्ति तर्हि तस्य कुत्रचित् आरोपः जातः, यथा शुक्तौ रूप्यं भ्रान्त्या प्रतीयते, रज्जौ सर्पः भ्रान्त्या प्रतीयते। यदा एवं तदा रज्जौ सर्पः आरोपितः इति वक्तव्यं। वस्तुगत्या पुरतः यदस्ति तस्मिन् मिथ्याभूतं वस्तु आरोपितम् इति वक्तव्यं। रज्जौ सर्पः आरोपितः, शुक्तौ रजतम् आरोपितम् इति उच्यते। तद्वदेव परमार्थदृष्ट्या प्रपञ्चोऽपि यदि मिथ्या तर्हि सः कुत्र आरोपितः इति चेत् सद्रूपे ब्रह्मणि आरोपितः इति वक्तव्यम्। यतोहि सद्रूपेण भासमानं ब्रह्मचैतन्यमेव खलु परमार्थसत्यम्, अन्यत् सर्वं मिथ्या चेत् मिथ्याभूतः सर्वोऽपि अयं दृश्यप्रपञ्चः सद्रूपे ब्रह्मणि अध्यस्तः, सद्रूपे ब्रह्मचैतन्ये अध्यस्तः इति वक्तव्यं। सर्वोऽपि प्रपञ्चः, एतावत् पर्याप्तम्। इदानीम् अद्वैतज्ञानम् एतावत् पर्याप्तं प्रक्रियां निरूपयितुम्। इदं मनसि यदि वर्तते तर्हि इदं मया वक्ष्यमाणम् अवगन्तुं शक्यते। यस्मिन् चैतन्ये सर्वोऽप्ययं प्रपञ्चः अध्यस्तः तस्य चैतन्यस्य भासा सर्वमिदं विभाति इति, तस्य भासा सर्वमिदं विभाति इति श्रुतेरर्थः। तमेव भान्तमनुभाति सर्वं, तस्य भासा सर्वमिदं विभाति इत्युक्तं किल। तस्या श्रुतेः कः अर्थः? यस्मिन् चैतन्ये सर्वमिदं जगत् अध्यस्तं तस्य चैतन्यस्य भासा सर्वमिदं विभाति। इदं मनसि निधाय पश्यन्तु,
एकैकोऽपि अस्माकं पुरतो भासमानः विषयः चैतन्ये अध्यस्तः इति वक्तव्यं। यतोहि जगत् इत्युक्ते एकः पदार्थो न। जगत् नाम किं? कश्चन एकः पदार्थो वा? न। सर्वोऽपि सर्वविषयसमूहः जगदित्युच्यते। जगत् गच्छति इति जगत् विषयसमूहः इत्येवर्थः। प्रपञ्चः सर्वोऽपि प्रपञ्चः इत्युक्ते प्रत्येकमपि विषयः इत्यर्थः। तर्हि प्रत्येकमपि विषयः चैतन्ये अध्यस्तः। मम पुरतः विद्यमानम् इदं पुस्तकं कुत्र अध्यस्तं? चैतन्ये अध्यस्तम्। दूरे विद्यमानः वृक्षः कुत्र अध्यस्तः? सोऽपि चैतन्ये अध्यस्तः। अन्यद् यद्यद् मया पुरतः दृश्यते तत्सर्वं कुत्र अध्यस्तं? चैतन्ये अध्यस्तम्। तर्हि एकं कार्यं कुर्मः, इदं चैतन्यं विषयभेदेन विषयावच्छिन्नचैतन्यम् इति वदामः। इत्युक्ते यस्य चैतन्यस्य प्रकाशेन विषयः विषयस्य प्रकाशो वक्तव्यः, यस्मिन् चैतन्ये विषयः अध्यस्तः तच्चैतन्यं विषयावच्छिन्नचैतन्यम् इति वदामः। तथा च पुस्तकं कुत्र अध्यस्तं? पुस्तकावच्छिन्नचैतन्ये अध्यस्तम्। पुस्तकं कथं प्रकाशते? पुस्तकावच्छिन्नचैतन्येन प्रकाशते। एतत् का विषयद्वयं स्पष्टं जातम्। यत् वस्तु विषये चैतन्ये अध्यस्तं तत् चैतन्यप्रकाशेन प्रकाशते इति। तर्हि एकं तु एतावता स्पष्टीकृतं मया, किं विषयगतप्रत्यक्षत्वप्रयोजकं किम् इति मया इदानीम् उक्तम्। कः विषयः प्रत्यक्षो भवति इत्यस्य उत्तरमागतम्। अस्माकं पुरतः कः विषयः प्रत्यक्षो भवति? यः विषयः चैतन्ये अध्यस्तः सः प्रत्यक्षो भवति। तर्हि चैतन्य अध्यस्तत्वं विषये अस्ति खलु, तदेव विषयगतप्रत्यक्षत्वप्रयोजनम् इति वक्तुं शक्यते। अस्मिन् विषये किञ्चित् परिष्कारोऽपि कर्तव्यः, सः अग्रे करिष्यते। इदानीं सर्वम् उच्यते चेत् मिश्रीकरणं कृतं स्यात्, तथा मास्तु। एवञ्च एतावता इदं मया उक्तं, लोके पदार्थानां प्रकाशः कथं जायते, ज्ञानं कथं जायते इत्युक्ते यस्मिन् चैतन्ये विषयः अध्यस्तः तस्य चैतन्यस्य प्रकाशेन विषयस्य प्रकाशो जायते इति वक्तव्यं भवति। तदा एका शङ्का भवति, सर्वोऽपि विषयः चैतन्ये अध्यस्तः, सर्वदा चैतन्ये अध्यस्तः, चैतन्यं च सदा स्वप्रकाशं भवति, तदा चैतन्यं भासते भासमानेन चैतन्येन विषयोऽपि सर्वदा भासेत किल इति। विषयावच्छिन्नचैतन्येन विषयः सर्वदा प्रकाश्यते किल? एवं सर्वदा प्रकाश्यते इति अङ्गीकर्तव्यम्। यदि विषयावच्छिन्नचैतन्येन विषयः सर्वदा प्रकाश्यते तर्हि मम सर्वदा विषयप्रकाशः स्यात्। सर्वोऽपि विषयः सर्वस्य कृते सर्वदा प्रकाशेत इति आपत्तिः स्यात्। अवगतं वा? सर्वोऽपि विषयः स्वप्रकाशे चैतन्ये अध्यस्तः अस्ति, स्वप्रकाशेन तेन चैतन्येन सर्वोऽपि विषयः सर्वदा प्रकाश्यमानः वर्तते। तर्हि सर्वस्यापि जन्तोः सर्वेऽपि विषयाः सर्वदा प्रत्यक्षतया प्रकाशिताः स्युः, प्रकाश्येरन् इति शङ्का भवति। तदानीं तां शङ्कां परिहर्तुं तत्र काचन व्यवस्था कर्तव्या। तां व्यवस्थां कर्तुमेव इतः परं यत्नः क्रियते। कां व्यवस्थां कुर्मः इति चेत्, एकां व्यवस्थां कुर्मः, चैतन्यं तत्र इदानीं पृष्टं चोद्यं पुनः एकवारं निरूपणीयमस्ति। चैतन्यं स्वप्रकाशम् इति कृत्वा तत्र
अध्यस्तः विषयः सर्वदा प्रकाश्येत इति उक्तं खलु, प्रकाश्येत, परन्तु एतावता मम सर्वदा सः विषयः ज्ञायेत इति कथं भवता उच्यते? चैतन्येन प्रकाश्यते तावदा अहं कथं जानामि? प्रश्नः अवगतो वा? चैतन्येन विषयावच्छिन्नचैतन्येन विषयः सर्वदा प्रकाश्यताम्, तावता मम विषयज्ञानं कथं भवति इति प्रष्टव्यम्। वस्तुगत्या मम विषयज्ञानं न भवत्येव, विषयावच्छिन्नचैतन्येन प्रकाश्यमानं मया कथं ज्ञातुं शक्यते इति। यतोहि मया विषयः ज्ञातव्यश्चेत् मया प्रकाशनीयम्, अहं न विषयावच्छिन्नं चैतन्यम्, अहं विषयावच्छिन्नचैतन्यं न, अहं तर्हि कः? अहं तु अन्तःकरणावच्छिन्नचैतन्यं भवामि। शास्त्रीयप्रक्रियानुसारेण इदमुच्यते। शास्त्रीयप्रक्रियां पश्यामश्चेत् अहं नाम जीवः, जीवः कः? अन्तःकरणावच्छिन्नं चैतन्यं जीवः। अन्तःकरणं शरीरस्य अन्तः वर्तते, शरीरस्य अन्तः विद्यमानं यदन्तःकरणं तेन अवच्छिद्यमानं चैतन्यं तदेव अहम् इति अहं पश्यामि। मया प्रकाश्यते चेत् अथवा मम कृते विषयप्रकाशकं यत् चैतन्यमस्ति तेन चैतन्येन प्रकाश्यते चेत् मम कृते विषयप्रकाशो भवति। विषयावच्छिन्नं चैतन्यं तु मम कृते विषयप्रकाशकम् इति मया कथं वक्तुं शक्यते? यतोहि चैतन्यस्य वस्तुगत्या परमार्थतः एकत्वेपि वयम् इदानीं व्यवस्थां कर्तुं विभागं कुर्मः। विभागं कृत्वा वयम् एकां व्यवस्थां करिष्यामः इदानीं। तादृशव्यवस्था यदा क्रियते तदानीम् एतादृशं चोद्यम् आगच्छति, का व्यवस्था इति चेत्, प्रथमतः व्यवस्थाकरणाय अस्माभिः जीवो नाम कः, जीवचैतन्यं नाम किं, विषयचैतन्यं नाम किं, जीवस्य कृते विषयप्रकाशकं चैतन्यं किम् इति वक्तव्यम्। तदा उच्यते अन्तःकरणावच्छिन्नं चैतन्यं, प्रमातृचैतन्यम्, अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं, प्रमाणचैतन्यं, विषयावच्छिन्नचैतन्यं, विषयचैतन्यम् इति एकं विभागं कुर्मः। अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं ज्ञानम् इत्युच्यते। अन्तःकरणावच्छिन्नं चैतन्यं जीवः ज्ञाता इत्युच्यते। एतद्वयम् आदौ अवगन्तव्यम्। अन्तःकरणावच्छिन्नं चैतन्यं ज्ञानाश्रयः ज्ञाता, अहं न ज्ञानम्, अहं ज्ञानवान्। तर्हि ज्ञानं किम्? अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं ज्ञानं, तदेव प्रमाणचैतन्यम् इति शब्देन उच्यते। प्रमाणचैतन्यं नाम प्रमा इत्यर्थः, ज्ञानम् इति स्वीक्रियताम्। प्रमाणचैतन्यं नाम प्रमा अथवा ज्ञानम् इत्यर्थः तस्य। अन्तःकरणावच्छिन्नचैतन्यम् इत्युक्ते ज्ञाता इत्यर्थः। विषयावच्छिन्नचैतन्यम् इत्युक्ते किम् इति पूर्वमेव उक्तम्। अत्र विषयावच्छिन्नचैतन्यम् इति यदस्ति तत् विषयदेशे अस्ति। अहं विषयदेशे अस्मि वा? नास्मि, अहं तु अन्यत्र अस्मि। मम पुरतः विषयो वर्तते, अहं तु विषयं पश्यन् किञ्चित् पृष्ठतः अत्र उपविशन्नस्मि। तर्हि अन्तःकरणावच्छिन्नचैतन्यम् इदानीं कुत्र अस्ति? विषयदेशे अस्ति वा? नास्ति, किञ्चित् दूरे अस्ति। विषयावच्छिन्नचैतन्यं कुत्र अस्ति? विषयदेशे अस्ति। अत्र अन्तःकरणावच्छिन्नचैतन्यम् अहं विषयं कदा द्रष्टुं शक्नोमि? विषयं कदा ज्ञातुं शक्नोमि? कदा प्रत्यक्षीकर्तुं शक्नोमि इत्युक्ते मदीयेन ज्ञानेन विषयीक्रियते चेत्
मदीयेन ज्ञानेन प्रकाश्यते चेत् द्रष्टुं शक्यते। मम विषयप्रकाशकं यत् ज्ञानं तेन ज्ञानेन यदा विषयः विषयीक्रियते अथवा प्रकाश्यते तदानीं मया विषयः अवगन्तुं शक्यते। अहं पुस्तकं पश्यामि इत्यनुभवः मम भवति। अहं पुस्तकं पश्यामि इति अंशत्रयमस्ति खलु। अहम् इति एकः अंशः, पुस्तकम् इत्यपरः अंशः, पश्यामि इत्यपरः अंशः। अहम् इत्यनेन ज्ञाता उच्यते। तस्य ज्ञाता इत्यस्य कः का परिभाषा इदानीं कृता? अन्तःकरणावच्छिन्नचैतन्यं ज्ञाता, प्रमाता, प्रमाता अथवा ज्ञाता, प्रमातृचैतन्यम् इति। अहमपि चैतन्यस्वरूपः, तस्मात् प्रमातृचैतन्यम् इति वदामि। मम यत् ज्ञानमस्ति तदपि चैतन्यस्वरूपं खलु, तस्मात् तस्य का संज्ञा कृता? प्रमाणचैतन्यम् इति संज्ञा कृता। विषयः यस्मिन् चैतन्ये अध्यस्तः तदपि चैतन्यं खलु, तस्मात् तस्य विषयावच्छिन्नचैतन्यम् इति संज्ञा कृता। इयं संज्ञा, इदं संज्ञात्रयं मनसि सम्यग् अवधारणीयम्। विषयस्य ज्ञाता यः अस्मि अहम्, अहमपि चैतन्यस्वरूपः, मम का संज्ञा? प्रमातृचैतन्यम् इति संज्ञा। मम कृते विषयप्रकाशकं यत् ज्ञानं तदपि चैतन्यं खलु, तस्य का संज्ञा? प्रमाणचैतन्यम् इति संज्ञा। विषयः यस्मिन् चैतन्ये अध्यस्तः तस्य विषयचैतन्यम् अथवा प्रमेयचैतन्यम् इति संज्ञा। इदानीं चोद्यं किमासीत् इत्युक्ते, विषयचैतन्यं विषयदेशे अस्ति, तच्च स्वप्रकाशमस्ति, तेन स्वप्रकाशचैतन्येन विषयः सर्वदा प्रकाश्यमानः वर्तते, अस्तु तथापि मम विषयप्रकाशः कथं स्यात्? यतोहि अहं विषयदेशे नास्मि, अहं च अन्तःकरणावच्छिन्नचैतन्यम् अन्यत्र अस्मि। मम कृते विषयप्रकाशकं यत् प्रमाणचैतन्यं तदपि अन्तःकरणं यत्र वर्तते तत्रैव अस्ति, अन्तःकरणं शरीरस्य अन्तः वर्तते, विषयदेशे नास्ति। एवञ्च अहमपि अत्र अस्मि, मम कृते विषयप्रकाशकं यत् प्रमाणचैतन्यं तदपि अत्रैव अस्ति, न तु विषयदेशे। मम कृते विषयप्रकाशकम् इत्यस्य कोऽर्थः अयमेव अर्थः, मया पूर्वमेव उक्तं, पुनः वदामि, मदीयेन ज्ञानेन यत् विषयीक्रियते तदेव मया ज्ञायते इत्युच्यते। एवं खलु, इदं सर्वेषां शास्त्रकाराणां सम्मतं, मदीयेन ज्ञानेन यत् विषयीक्रियते तदेव मया ज्ञायते इत्युच्यते। मदीयेन प्रत्यक्षज्ञानेन यद् विषयीक्रियते तत् मया प्रत्यक्षीक्रियते इत्युच्यते। समीचीनं। तर्हि मदीयं ज्ञानं नाम कः पदार्थः? वृत्त्यवच्छिन्नचैतन्यम् इति। वृत्त्यवच्छिन्नचैतन्येन यत् विषयीक्रियते तदेव मया ज्ञायते इति वक्तव्यं भवति इति एतावता सिद्धान्तकृतः। वृत्त्यवच्छिन्न, मम कृते विषयप्रकाशकं ज्ञानं नाम किं? मम ज्ञानं किं? तत् मदीय अन्तःकरणवृत्त्यवच्छिन्नचैतन्यं, तेन चैतन्येन यत् प्रकाश्यते तदेव मया ज्ञातुं शक्यते। तत्र विषयदेशे विद्यमानेन विषयावच्छिन्नचैतन्येन चैतन्येन यत् प्रकाश्यते तत् मया ज्ञातुं शक्यते इति कथं? न शक्यते। तस्मात् मया विषयः ज्ञातव्यश्चेत् किं कर्तव्यम् इदानीम्? किमपि न कर्तव्यम्। सुलभम् उपायं प्रदर्शयति ग्रन्थकारः, अभेदाभिव्यक्ति स्वीक्रियताम् इति। यत् चैतन्यं, यत् चैतन्यं प्रागेव विषयं प्रकाशयत् विराजते, तेन चैतन्येन सह
मदीय ज्ञान पदार्थस्य ऐक्यं स्वीक्रियताम् इति उपदिशति ग्रंथकारः इयमेव अभेदाभिव्यक्तिः इत्युच्यते इत्युक्ते स्पष्टीकरोमि विषयावच्छिन्न चैतन्यम् इति एकं निरूपितं खलु अनेन विषयावच्छिन्न चैतन्येन विषयः सर्वदा प्रकाश्यते इत्युक्तम् तर्हि मम विषयप्रकाशः अपेक्षते चेत् अहं किं करवाणि मदीयज्ञानं विषयावच्छिन्नचैतन्यञ्च एकीकुर्मः एकीकरोमि मदीयं विषयप्रकाशकं यच्चैतन्यं तच्चैतन्यं विषयावच्छिन्नचैतन्येन सह एकं यदि भवति तर्हि विषयावच्छिन्नचैतन्येन प्रकाश्यमानो विषयः मम कृते विषयप्रकाशकेन मदीयज्ञानेनापि प्रकाशितो भवति मम कृते विषयप्रकाशकं चैतन्यं किम् अन्तःकरणवृत्त्यवच्छिन्नचैतन्यम् अथवा प्रमाणचैतन्यम् अनेन प्रमाणचैतन्येन नूतनतया विषयः प्रकाशनीयः इति नास्ति सः क्लेशो मास्तु किन्तु किं कुर्मः प्रागेव विषयं प्रकाशयन् यः पदार्थः आस्ते तेन सह ऐक्यं प्राप्नोतु विषयावच्छिन्नचैतन्यं विषयं प्रकाशयदास्ते तेन विषयावच्छिन्नचैतन्येन सह यदि मम कृते विषयप्रकाशकेन वृत्त्यवच्छिन्नचैतन्य विषयप्रकाशकस्य वृत्त्यवच्छिन्नचैतन्यस्य ऐक्यं भवति तर्हि सः विषयः मयापि प्रकाशितो भवति मदीयज्ञानेनापि विषयीकृतो भवति इत्युक्ते एकं कार्यं पूर्वमेव यः कुर्वन्नस्ति तेन सह ऐक्यं प्राप्तं चेत् मयापि तत् कार्यं क्रियते इति वक्तुं शक्यते खलु तत् कार्यं पूर्वमेव कुर्वन् कश्चन वर्तते अहं तेन सह एकीभूतः एकीभूतश्चेत् मयापि क्रियते इति वक्तुं शक्यते लोकेपि तथा उच्यते यद्यपि एकीभवितुं न शक्नोमि तथापि एवं क्रियते खलु एका गोष्ठी अस्ति तस्यां गोष्ठ्यां किञ्चित् कार्यं प्रवर्तते तन्मध्ये गत्वा अहमपि उपविशामि चेत् मयापि तत् कार्यं क्रियते इति अन्ये चिन्तयन्ति तद्वत् तद्वत् इत्येव एतत् सर्वं समीचीनम् उदाहरणं न किमपि बुद्ध्यारोहार्थम् उच्यते तावदेव विषयप्रकाशकेन चैतन्येन ऐक्यं यदि प्राप्नोति मम कृते विषयप्रकाशकस्य चैतन्यस्य मम कृते विषयप्रकाशकस्य मदीयचैतन्यस्य विषयावच्छिन्नचैतन्येन सह ऐक्यं यदि भवति तर्हि विषयावच्छिन्नचैतन्येन प्रागेव प्रकाश्यमानो विषयः मम कृतेपि प्रकाशितो भवति इति वक्तव्यम् अस्तु तर्हि इदं कथं सम्भवति इति वक्तव्यं तच्च अत्यन्तं सरलम् एतावता निरूपणं तु जातमेव इदानीं किं कर्तव्यम् अत्यन्तं सुलभम् विषयावच्छिन्नचैतन्यस्य अन्तःकरणवृत्त्यवच्छिन्नचैतन्यस्य च ऐक्यं वक्तव्यं तावदेव अन्तःकरणवृत्त्यवच्छिन्नं चैतन्यं प्रमाणचैतन्यं तदेव चैतन्यं मम कृते मम ज्ञानमित्युच्यते मम ज्ञानेन यद्विषयीक्रियते यत् प्रकाश्यते तदेव मया ज्ञायते इति वक्तुं शक्यते तदर्थं किं कर्तव्यं मम ज्ञानस्य विषयावच्छिन्नचैतन्यस्य च ऐक्यं वक्तव्यम् मम ज्ञानं नाम किं तद् कः पदार्थः वृत्त्यवच्छिन्नचैतन्यं तर्हि किं कर्तव्यम् इत्युक्ते अन्तःकरणं शरीरस्य अन्तः अस्ति अन्तःकरणवृत्तिरपि शरीरस्य अन्तः अस्ति इति भवता चिन्त्यते तथा न अन्तःकरणं किञ्चित् शरीरात् बहिर्गच्छतु अन्तःकरणं शरीरस्य अन्तः किमर्थं स्थाप्यते बहिरपि गच्छतु किञ्चित् यदा विषयेण सह सन्निकर्षो भवति तदानीं इन्द्रियप्रणालिकया अन्तःकरणं विषयदेशं गच्छति इति तदर्थमेव स्वीकृतम् यदा अन्तःकरणं विषयदेशं गच्छति तदा विषयाकारा काचन वृत्तिरुपजायते एतादृशवृत्त्या अवच्छिन्नं यत् चैतन्यं तदेव वृत्त्यवच्छिन्नचैतन्यम् इत्युच्यते इदं च वृत्त्यवच्छिन्नचैतन्यम् इदानीं कुत्र अस्ति इत्युक्ते वृत्तिः यत्र अस्ति तत्रैव अस्ति वृत्त्यवच्छिन्नचैतन्यं कुत्र अस्ति इति पृष्टे किं वक्तव्यं वृत्तिः यत्र अस्ति तत्रैव अस्ति
वृत्तिः कुत्र अस्ति विषयदेशे अस्ति तर्हि वृत्त्यवच्छिन्नचैतन्यमपि विषयदेशे अस्ति विषयावच्छिन्नचैतन्यं कुत्र अस्ति विषयदेशे अस्ति इदानीं वृत्त्यवच्छिन्नचैतन्यम् अथवा मम ज्ञानं मया पुनः पुनः तदेव उच्यते सा परिभाषा मनसि स्थाप्यताम् एतत् अनया मया उक्तरीत्या निरूप्यते चेत् स्वयं बोधाय अन्येषां कृते बोधनाय च उपयुज्यते अन्यथा इदं बोधयितुं न शक्यते तदर्थम् उच्यमानमस्ति मम ज्ञानम् इति यः पदार्थः कः पदार्थः वृत्त्यवच्छिन्नचैतन्यं तत् कुत्र अस्ति विषयदेशे अस्ति विषयदेशे अस्ति विषयावच्छिन्नचैतन्यं कुत्र अस्ति सोपि विषयदेशे अस्ति तदानीम् उपाध्योः एकदेशस्थत्वे उपहितयोः भेदो न भवति इति कश्चन न्यायः स्वीक्रियते चैतन्यस्य वास्तविकभेदः अस्माकं सिद्धान्ते नास्ति किन्तु औपाधिक एव भेदः उपाधिद्वयेन चैतन्यस्य भेदः निरूपितः आसीत् वृत्तिरूपः एकः उपाधिः विषयरूपः अपरः उपाधिः इदानीं वृत्तिः कुत्र अस्ति विषयदेशे अस्ति विषयोऽपि तत्रैव अस्ति इति कृत्वा वृत्तेर्विषयस्य च एकस्मिन् देशे विद्यमानत्वात् तदवच्छिन्नचैतन्ययोः पूर्वं यः निरूपितः औपाधिकभेदः सः इदानीं नास्ति तथा च किं जातं विषयप्रकाशकेन विषयचैतन्येन सह वृत्त्यवच्छिन्नचैतन्यस्य ऐक्यं प्राप्तम् ऐक्यं प्राप्तं तात्कालिकमैक्यमिदं नित्यम् ऐक्यं न तात्कालिकम् ऐक्यं भवति तेन किं जातम् इत्युक्ते विषयावच्छिन्नचैतन्यं यत् कार्यं करोति तदेव कार्यं विषयावच्छिन्नचैतन्य अभिन्नं वृत्त्यवच्छिन्नचैतन्यमपि करोति इति वक्तुं शक्यते विषयावच्छिन्नचैतन्यं किं कार्यं करोति विषयप्रकाशरूपं कार्यं करोति तर्हि विषयावच्छिन्नचैतन्याभिन्नं यद्वृत्त्यवच्छिन्नचैतन्यं तदपि किं कार्यं करोति विषयप्रकाशरूपं कार्यं करोति तथा च किमेतावता निरूपितं भवति इत्युक्ते मया विषयः प्रकाशितो भवति इति निरूपितं भवति मया विषयप्रकाश्यते इत्यस्य कोऽर्थः मदीयज्ञानेन विषयीक्रियते इत्यर्थः मदीयज्ञानम् इदानीं किं तत् मदीयज्ञानं नाम अन्तःकरणवृत्त्यवच्छिन्नचैतन्यं तस्य का स्थितिः इदानीं विषयावच्छिन्नचैतन्येन ऐक्यं तर्हि विषयावच्छिन्नचैतन्येन यद्विषयीक्रियते यः विषयः विषयीक्रियते प्रकाश्यते स एव विषयः तदभिन्नेन मदीयज्ञानेन अपि प्रकाश्यते तथा च मया विषयः ज्ञायते इति निरूपयितुं शक्यते प्रत्यक्षं ज्ञायते इत्यपि निरूपयितुं शक्यते एतावता मया प्रत्यक्षपरोक्षविभागः कथम् इति न स्पष्टीकृतः सः इतः परं स्पष्टीकर्तव्यः अन्येपि केचन विषयाः निरूपणीयाः भवन्ति किञ्चित् विरामं स्वीकृत्य यथा ह्यः तथा अद्यापि किञ्चित् विरामं स्वीकृत्य एकः प्रश्नः केनचित् लिखितः एकः एव प्रश्नः वर्तते आशुतोषसिंहः इति यदि पितृत्वेन रूपेण इन्द्रियेण न दृश्यते तर्हि कथं मनुष्यत्वेन इन्द्रियप्रत्यक्षम् अङ्गीकर्तव्यं मनुष्यत्व अपि पितृत्ववत् अपरं जाति एव अस्ति किल समीचीनम् अस्य समाधानं सुलभमस्ति नैयायिकानां रीत्या इति एव न सामान्यतः येन इन्द्रियेण या व्यक्तिः गृह्यते तन्निष्ठा जातिरपि तेनैव इन्द्रियेण गृह्यते इति स्वीकृतमस्ति मनुष्यत्वं शरीरे विद्यमाना जातिः तादृशं हस्तचरणादियुक्तं यदा शरीरं दृश्यते तत्र मनुष्यत्वमस्ति इति वयं स्पष्टम् अवगच्छामः यतोहि अयमस्माकम् अनुभवः कश्चन मनुष्यः यदा आगच्छति तदा अयं मनुष्यो वा अन्यो वा इति सन्देहो न जायते समीचीनं खलु
दृष्ट्वा एव ज्ञायते मनुष्य इति। एतत् कथम् इत्युक्ते मनुष्यत्वं तत्र विद्यमाना जातिः सा करचरणादि अवयवैः सह सन्निकर्षयति अभिव्यज्यते इति कृत्वा येन इन्द्रियेण शरीरं गृह्यते तेनैव इन्द्रियेण शरीरे विद्यमाना मनुष्यत्वजातिरपि गृह्यते गोत्वजातिरपि गृह्यते पशुत्वजातिरपि पशुत्वं जातिर्न एवं रूपेण या जातयः भवन्ति सा सर्वा गृह्यन्ते इति वक्तुं शक्यते। पितृत्वं तु तथैव गृह्यताम् इति पृष्टे न पितृत्वं न जातिः येन इन्द्रियेण या जातिः या व्यक्तिः गृह्यते तन्निष्ठा जातिः तेन इन्द्रियेण गृह्यते इति खलु नियमः तन्निष्ठः सर्वोऽपि धर्मः तेन इन्द्रियेण गृह्यते इति नास्ति नियमः पितृत्वं जातिर्न किन्तु पूर्वोक्तरीत्या पुंस्त्वे सति अपत्यजनकत्वं पितृत्वम् इति वक्तव्यं तत्तु जातिर्न इति कृत्वा इन्द्रियेण गृह्यते इति वक्तुं न शक्यते। अस्माकम् अनुभवोऽपि तथैव यतोहि कश्चन पुरुषः आगच्छति सः मनुष्यः इति वक्तुं दृश्यते चेत् पर्याप्तं चक्षुषा दृष्ट्वा अयं मनुष्यः इति वक्तुं शक्यते। पुत्रम् उत्पादितवान् वा इति पृष्ट्वा एव ज्ञातव्यं खलु दृष्ट्वा अवगन्तुं शक्यते वा नैव अवगन्तुं शक्यते तस्मात् अयं कस्यचित् पिता वान् वा इति तु न ज्ञातुं शक्यते दृष्ट्वा न ज्ञातुं शक्यते इति अस्माकम् अनुभवः। तदनुसारेण मया उक्तं पितृत्वेन रूपेण न प्रत्यक्षीक्रियते इति अवगतं खलु अवगतमिति एवं तर्हि इतोपि पञ्चनिमेषेषु पुनर्मिलामः।